ओम श्री गणेशाय नमः। अथ श्री विष्णु अष्टक स्तोत्रम्। विष्णुं विशालारुणपद्मनेत्रं विभान्तमीशाम्बुजयोनिपूजितं सनातनं सन्मतिशोधितं परं पुमान् समाद्यं सततं प्रपद्ये। कल्याणदं कामफलप्रदायकं कारुण्यरूपं कलिकल्मषघ्नं कलानिधिं कामतनूजमाद्यं नमामि लक्ष्मीसमहं महान्तं। पीताम्बरं भृङ्गनिभं पितामहं प्रमुख्यवन्द्यं जगदादिदेवं किरीटकेयूरमुखः प्रशोभितं श्रीकेशवं सन्ततमानतोऽस्मि। भुजङ्गतल्पं भुवनैकनाथं पुनः पुनः स्वीकृतकायमाद्यं पुरन्दराद्यैरपि वन्दितं सदा मुकुन्दमद्यन्तमनोहरं भजे। श्रीराम्बुरासेरभितः स्फुरन्तं शयानमाद्यन्तमहीनमव्ययं सत्सेवितं सारसनाथमुच्चैः विघोषितं केशिनिषूदनं भजे। भक्तार्तिहन्तारमहरनिशं तं मुनीन्द्रपुष्पाञ्जलिपादपङ्कजं भवघ्नमाथा रमहाश्रियं परं परापरं पङ्कजलोचनं भजे। नारायणं दानवकानलालनं नताप्रियं नामविहीनमव्ययम् हर्तुं भुवो भारमनन्तविग्रहं सस्वीकृतस्मावरमीडितोऽस्मि। नमोऽस्तु ते नाथ वरप्रदायिन् नमोऽस्तु ते केशवकिङ्करोऽस्मि। नमोऽस्तु ते नारदपूजिताङ्घ्रे नमो नमस्त्वच्चरणं प्रपद्ये। विष्णुवष्टकमिदं पुण्यं यः पठेद् भक्ति तो नरः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति। विष्णुं विशालारुणपद्मनेत्रं विभान्तमीशाम्बुजयोनिपूजितं सनातनं सन्मतिशोधितं परं पुमान् समाद्यं सततं प्रपद्ये। कल्याणदं कामफलप्रदायकं कारुण्यरूपं कलिकल्मषघ्नं कलानिधिं कामतनूजमाद्यं नमामि लक्ष्मीसमहं महान्तं। पीताम्बरं भृङ्गनिभं पितामहं प्रमुख्यवन्द्यं जगदादिदेवं किरीटकेयूरमुखः प्रशोभितं श्रीकेशवं सन्ततमानतोऽस्मि। भुजङ्गतल्पं भुवनैकनाथं पुनः पुनः स्वीकृतकायमाद्यं पुरन्दराद्यैरपि वन्दितं सदा मुकुन्दमद्यन्तमनोहरं भजे। श्रीराम्बुरासेरभितः स्फुरन्तं शयानमाद्यन्तमहीनमव्ययं सत्सेवितं सारसनाथमुच्चैः विघोषितं केशिनिषूदनं भजे। भक्तार्तिहन्तारमहरनिशं तं
मुनीन्द्रपुष्पाञ्चलिपादपङ्कजम् भवग्नमाथा रमहाश्रियं परं परापरं पङ्कजलोचनं भजे नारायणं दानवकानलालनं नता प्रियं नाम विहीनमव्ययम् हर्तुं भुवो भारमनन्तविग्रहम् सस्वीकृतस्मा वरमीडितोऽस्मि नमोऽस्तु ते नाथ वरप्रदायिन् नमोऽस्तु ते केशव किङ्करोऽस्मि नमोऽस्तु ते नारद पूजिताङ्घ्रे नमो नमस्त्वच्चरणं प्रपद्ये विष्णुवष्टकमिदं पुण्यं यः पठेद् भक्ति तो नरः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति विष्णुं विशालारुणपद्मनेत्रं विभान्तमीशाम्बुजयोनिपूजितं सनातनं सन्मतिशोधितं परम् पुमांसमाद्यं सततं प्रपद्ये कल्याणदं कामफलप्रदायकं कारुण्यरूपं कलिकल्मषघ्नं कलानिधिं कामतनूजमाद्यं नमामि लक्ष्मीसमहं महान्तम् पीताम्बरं भृङ्गनिभं पितामह प्रमुख्यवन्द्यं जगदादिदेवं किरीटकेयूरमुखः प्रशोभितं श्रीकेशवं सन्ततमानतोऽस्मि भुजङ्गतल्पं भुवनैकनाथं पुनः पुनः स्वीकृतकायमाद्यम् पुरन्दराद्यैरपि वन्दितं सदा मुकुन्दमद्यन्तमनोहरं भजे श्रीराम्बुरासेरभितः स्फुरन्तं शयानमाद्यन्तमहीनमव्ययम् सत्सेवितं सारसनाथमुच्चैः विघोषितं केशिनिषूदनं भजे भक्तार्तिहन्तारमहर्निशं तं मुनीन्द्रपुष्पाञ्चलिपादपङ्कजं भवग्नमाथा रमहाश्रियं परं परापरं पङ्कजलोचनं भजे नारायणं दानवकानलालनं नता प्रियं नाम विहीनमव्ययम् हर्तुं भुवो भारमनन्तविग्रहम् सस्वीकृतस्मा वरमीडितोऽस्मि नमोऽस्तु ते नाथ वरप्रदायिन् नमोऽस्तु ते केशव किङ्करोऽस्मि नमोऽस्तु ते नारद पूजिताङ्घ्रे नमो नमस्त्वच्चरणं प्रपद्ये विष्णुवष्टकमिदं पुण्यं यः पठेद् भक्ति तो नरः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति विष्णुं विशालारुणपद्मनेत्रं विभान्तमीशाम्बुजयोनिपूजितं सनातनं सन्मतिशोधितं परम् पुमांसमाद्यं सततं प्रपद्ये कल्याणदं कामफलप्रदायकं कारुण्यरूपं कलिकल्मषघ्नं कलानिधिं कामतनूजमाद्यं नमामि लक्ष्मीसमहं महान्तम्
पीताम्बरं भृङ्गनिभं पितामह प्रमुख्यवन्द्यं जगदादिदेवं किरीटकेयूरमुखः प्रशोभितं श्रीकेशवं सन्ततमानतोऽस्मि भुजङ्गतल्पं भुवनैकनाथं पुनः पुनः स्वीकृतकायमाद्यं पुरन्दराद्यैरपि वन्दितं सदा मुकुन्दमद्यन्तमनोहरं भजे श्रीराम्बुरासेरभितः स्फुरन्तं शयानमाद्यन्तमहीनमव्ययम् सत्सेवितं सारसनाथमुच्चैः विघोषितं केशिनिषूदनं भजे भक्तार्तिहन्तारमहरनिशं तं मुनीन्द्रपुष्पाञ्जलिपादपङ्कजं भवघ्नमाथा रमहाश्रियं परं परापरं पङ्कजलोचनं भजे नारायणं दानवकानलालनं नताप्रियं नाम विहीनमव्ययम् हर्तुं भुवो भारमनन्तविग्रहं सस्वीकृतस्मा वरमीडितोऽस्मि नमोऽस्तु ते नाथ वरप्रदायिन् नमोऽस्तु ते केशव किङ्करोऽस्मि नमोऽस्तु ते नारद पूजिताङ्घ्रे नमो नमस्त्वच्चरणं प्रपद्ये विष्णुवष्टकमिदं पुण्यं यः पठेद् भक्ति तो नरः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति विष्णुं विशालारुणपद्मनेत्रं विभान्तमीशाम्बुजयोनिपूजितं सनातनं सन्मतिशोधितं परं पुमांसमाद्यं सततं प्रपद्ये कल्याणदं कामफलप्रदायकं कारुण्यरूपं कलिकल्मषघ्नं कलानिधिं कामतनूजमाद्यं नमामि लक्ष्मीशमहं महान्तं पीताम्बरं भृङ्गनिभं पितामह प्रमुख्यवन्द्यं जगदादिदेवं किरीटकेयूरमुखः प्रशोभितं श्रीकेशवं सन्ततमानतोऽस्मि भुजङ्गतल्पं भुवनैकनाथं पुनः पुनः स्वीकृतकायमाद्यं पुरन्दराद्यैरपि वन्दितं सदा मुकुन्दमद्यन्तमनोहरं भजे श्रीराम्बुरासेरभितः स्फुरन्तं शयानमाद्यन्तमहीनमव्ययम् सत्सेवितं सारसनाथमुच्चैः विघोषितं केशिनिषूदनं भजे भक्तार्तिहन्तारमहरनिशं तं मुनीन्द्रपुष्पाञ्जलिपादपङ्कजं भवघ्नमाथा रमहाश्रियं परं परापरं पङ्कजलोचनं भजे नारायणं दानवकानलालनं नताप्रियं नाम विहीनमव्ययम् हर्तुं भुवो भारमनन्तविग्रहं सस्वीकृतस्मा वरमीडितोऽस्मि नमोऽस्तु ते नाथ वरप्रदायिन् नमोऽस्तु ते केशव किङ्करोऽस्मि
नमोऽस्तु ते नारदपूजिताङ्घ्रे नमो नमस्त्वच्चरणं प्रपद्ये। विष्णुवष्टकमिदं पुण्यं यः पठेद् भक्ति तो नरः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति। विष्णुं विशालारुणपद्मनेत्रं विभान्तमीशाम्बुजयोनिपूजितं सनातनं सन्मतिशोधितं परं पुमान् समाद्यं सततं प्रपद्ये। कल्याणदं कामफलप्रदायकं कारुण्यरूपं कलिकल्मषघ्नं कलानिधिं कामतनूजमाद्यं नमामि लक्ष्मीशमहं महान्तम्। पीताम्बरं भृङ्गनिभं पितामहं प्रमुख्यवन्द्यं जगदादिदेवं किरीटकेयूरमुखैः प्रशोभितं श्रीकेशवं सन्ततमानतोऽस्मि। भुजङ्गतल्पं भुवनैकनाथं पुनः पुनः स्वीकृतकायमाद्यं पुरन्दराद्यैरपि वन्दितं सदा मुकुन्दमद्यन्तमनोहरं भजे। श्रीराम्बुरासेरभितः स्फुरन्तं शयानमाद्यन्तमहीनमव्ययं सत्सेवितं सारसनाथमुच्चैः विघोषितं केशिनिषूदनं भजे। भक्तार्तिहन्तारमहर्निशं तं मुनीन्द्रपुष्पाञ्जलिपादपङ्कजं भवघ्नमाथा रमहाश्रियं परं परापरं पङ्कजलोचनं भजे। नारायणं दानवकानलालनं नताप्रियं नामविहीनमव्ययं हर्तुं भुवो भारमनन्तविग्रहं सस्वीकृतस्मावरमीडितोऽस्मि। नमोऽस्तु ते नाथ वरप्रदायिन् नमोऽस्तु ते केशवकिङ्करोऽस्मि। नमोऽस्तु ते नारदपूजिताङ्घ्रे नमो नमस्त्वच्चरणं प्रपद्ये। विष्णुवष्टकमिदं पुण्यं यः पठेद् भक्ति तो नरः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति। विष्णुं विशालारुणपद्मनेत्रं विभान्तमीशाम्बुजयोनिपूजितं सनातनं सन्मतिशोधितं परं पुमान् समाद्यं सततं प्रपद्ये। कल्याणदं कामफलप्रदायकं कारुण्यरूपं कलिकल्मषघ्नं कलानिधिं कामतनूजमाद्यं नमामि लक्ष्मीशमहं महान्तम्। पीताम्बरं भृङ्गनिभं पितामहं प्रमुख्यवन्द्यं जगदादिदेवं किरीटकेयूरमुखैः प्रशोभितं श्रीकेशवं सन्ततमानतोऽस्मि। भुजङ्गतल्पं भुवनैकनाथं पुनः पुनः स्वीकृतकायमाद्यं पुरन्दराद्यैरपि वन्दितं सदा मुकुन्दमद्यन्तमनोहरं भजे। श्रीराम्बुरासेरभितः स्फुरन्तं
शयानमाद्यन्तमहीनमव्ययम् सत्सेवितं सारसनाथमुच्चैः विघोषितं केशिनिषूदनं भजे। भक्तार्तिहन्तारमहर्निशं तं मुनीन्द्रपुष्पाञ्जलिपादपङ्कजं भवघ्नमाथा रमहाश्रियं परं परापरं पङ्कजलोचनं भजे। नारायणं दानवकानलालनं नताप्रियं नाम विहीनमव्ययम् हर्तुं भुवो भारमनन्तविग्रहं सस्वीकृतस्मावरमीडितोऽस्मि। नमोऽस्तु ते नाथ वरप्रदायिन् नमोऽस्तु ते केशव किङ्करोऽस्मि। नमोऽस्तु ते नारद पूजिताङ्घ्रे नमो नमस्त्वच्चरणं प्रपद्ये। विष्णुवष्टकमिदं पुण्यं यः पठेद् भक्ति तो नरः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति। विष्णुं विशालारुणपद्मनेत्रं विभान्तमीशाम्बुजयोनिपूजितं सनातनं सन्मतिशोधितं परं पुमांसमाद्यं सततं प्रपद्ये। कल्याणदं कामफलप्रदायकं कारुण्यरूपं कलिकल्मषघ्नं कलानिधिं कामतनूजमाद्यं नमामि लक्ष्मीशमहं महान्तम्। पीताम्बरं भृङ्गनिभं पितामह प्रमुख्यवन्द्यं जगदादिदेवं किरीटकेयूरमुखैः प्रशोभितं श्रीकेशवं सन्ततमानतोऽस्मि। भुजङ्गतल्पं भुवनैकनाथं पुनः पुनः स्वीकृतकायमाद्यं पुरन्दराद्यैरपि वन्दितं सदा मुकुन्दमद्यन्तमनोहरं भजे। श्रीराम्बुरासेरभितः स्फुरन्तं शयानमाद्यन्तमहीनमव्ययम् सत्सेवितं सारसनाथमुच्चैः विघोषितं केशिनिषूदनं भजे। भक्तार्तिहन्तारमहर्निशं तं मुनीन्द्रपुष्पाञ्जलिपादपङ्कजं भवघ्नमाथा रमहाश्रियं परं परापरं पङ्कजलोचनं भजे। नारायणं दानवकानलालनं नताप्रियं नाम विहीनमव्ययम् हर्तुं भुवो भारमनन्तविग्रहं सस्वीकृतस्मावरमीडितोऽस्मि। नमोऽस्तु ते नाथ वरप्रदायिन् नमोऽस्तु ते केशव किङ्करोऽस्मि। नमोऽस्तु ते नारद पूजिताङ्घ्रे नमो नमस्त्वच्चरणं प्रपद्ये। विष्णुवष्टकमिदं पुण्यं यः पठेद् भक्ति तो नरः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति।